अन्वर्थ संज्ञः सुमतिर् मुनिस्त्वं स्वयं मतं येन सुयुक्ति नीतं यतश्च शेषेषु मतेषु नास्ति सर्वक्रियाकारक तत्व सिद्धिः अनेकमेकं च तदेव तत्त्वं भेदान्वय ज्ञानमिदं हि सत्यं मृषोपचारोऽन्यतरस्य लोपे तच्छेष लोपोऽपि ततोऽनुपाख्यम् सतः कथञ्चित् तदसत्त्वशक्तिः केनास्ति पुष्पं तरुषु प्रसिद्धम् सर्वस्वभावच्युतमप्रमाणम् स्ववाग्विरुद्धं तव दृष्टितोऽन्यत् न सर्वता नित्यमुदयत्यपैति न च क्रियाकारकमत्र युक्तम् नैवासतो जन्म सतो न नाशो दीपस्तमः पुद्गल भावतोऽस्ति विधिर्निषेधश्च कथञ्चिदिष्टौ विवक्षया मुख्यगुणव्यवस्था इति प्रणेति सुमतस्तवेयम् मतिप्रवेकस्त्वतोऽस्तु नाथ। सुमतिनाथ भगवान की जय।